ओम अस्मद्गुरुभ्यो नमः। ओम अस्मत्परमगुरुभ्यो नमः। श्रीरामचंद्रपरब्रह्मणे नमः। श्रीरामरक्षास्तोत्रमो। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम्। चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं प्रोक्तं महापातकनाशनम्। ध्यात्वा नीलोत्पलश्यामं रामं राजीवलोचनम्। जानकी लक्ष्मणोपेतं जटामकुटमण्डितं सासितूणधनुर्बाणपाणिं नक्तं चरांतकं। स्वलीलया जगत्त्रातुं आविर्भूतमजं विभुं। रामरक्षां पठेत् प्राज्ञः पापघ्नीं सर्वकामदां। शिरो मे राघवः पातु फालं दशरथात्मजः। कौसलेयो दृशौ पातु विश्वामित्रः प्रियः श्रुती। घ्राणं पातु मखत्राता मुखं सौमित्रिवत्सलः। जिह्वां विद्यानिधिः पातु कण्ठं भरतवन्दितः। स्कन्धौ दिव्यायुधः पातु भुजौ भग्नेशकार्मुकः। करौ सीतापतिः पातु हृदयं जामदग्न्यजित्। मध्यं पातु खरध्वंसी नाभिं जाम्बवदाश्रयः। सुग्रीवेशः कटी पातु शक्तिनी हनुमत्प्रभुः। ऊरू रघुत्तमः पातु रक्षः कुलविनाशकृत्। जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः। पादौ विभीषणः श्रीदः पातु रामो अखिलं वपुः। जानुनी सेतुकृत्पातु जङ्घे दशमुखान्तकः। पादौ विभीषणः श्रीदः पातु रामो अखिलं वपुः। एतां रामबलोपेतां रक्षां यः सुकृती पठेत् सचिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलव्योमचारिणश्छद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामभिः। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैः भुक्तिं मुक्तिञ्च विन्दति। रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्भुक्तिं मुक्तिञ्च विन्दति। जगज्जयित्री
त्रैकमन्त्रेण रामनाम्नाभिरक्षितम्। यः कण्ठते धारयेत्तस्य करस्थाः सर्वसिद्धयः। जगज्जैत्र्यैकमन्त्रेण रामनाम्नाभिरक्षितम्। यः कण्ठते धारयेत्तस्य करस्थाः सर्वसिद्धयः। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। वज्रपञ्जरनामेदं यो रामकवचं स्मरेत्। अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम्। आदिष्टवान् यथा स्वप्ने रामरक्षामिमां हरः। तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः। आरामः कल्पवृक्षाणां विरामस्सकलापदाम्। अभिरामस्त्रिलोकानां रामः श्रीमान् रामः श्रीमान् सनः प्रभुः। आरामः कल्पवृक्षाणां विरामस्सकलापदाम्। अभिरामस्त्रिलोकानां रामः श्रीमान् सनः प्रभुः। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ। पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ। तरुणौ रूपसम्पन्नौ सुकुमारौ महाबलौ। पुण्डरीकविशालाक्षौ चीरकृष्णाजिनाम्बरौ। फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रौ दशरथस्त्यैतौ भ्रातरौ रामलक्ष्मणौ। फलमूलासिनौ दान्तौ तापसौ ब्रह्मचारिणौ। पुत्रौ दशरथस्त्यैतौ भ्रातरौ रामलक्ष्मणौ। शरणौ सर्वसत्त्वानां श्रेष्ठौ धर्मधनुष्मतां सर्वधनुष्मतां। शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मतां। रक्षः कुलनिहन्तारौ त्रायेतां नो रघूत्तमौ। आत्तसज्य धनुषा विशुस्पृषा वक्षयाशुगा। निषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम्। आत्तसज्य धनुषा विशुस्पृषावक्षयाशुगा। निषङ्गसङ्गिनौ रक्षणाय मम रामलक्ष्मणावग्रतः पथि सदैव गच्छताम्। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् मनोरथान्नश्च रामः पातु स लक्ष्मणः। रामो दाशरथि शूरो रामो दाशरथिः शूरो लक्ष्मणानुचरो बली। काकुत्सः पुरुषः पूर्णः
कौशल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभः श्रीमान् अप्रमेयपराक्रमः वेदान्तवेद्यो यज्ञेशः पुराणपुरुषोत्तमः जानकीवल्लभश्रीमानप्रमेयपराक्रमः इत्येतानि जपेन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः इत्येतानि जपेन्नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधाधिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूर्वादलश्यामं पद्माक्षं पीतवाससं स्तुवन्ति नामभिर्दिव्यैर्नते संसारिणो नराः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीराम राम रघुनन्दन राम राम श्रीराम राम भरताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये श्रीरामचन्द्रचरणौ मनसा स्मरामि श्रीरामचन्द्रचरणौ वचसा गृणामि श्रीरामचन्द्रचरणौ शिरसा नमामि श्रीरामचन्द्रचरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने नान्यं जाने नैव जाने न जाने माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनं तं वन्दे रघुनन्दनं लोकाभिरामं रणरङ्गधीरं
राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरंतं श्रीरामचंद्रं शरणं प्रपद्ये लोकाभिरामं रणरंगधीरं राजीवनेत्रं रघुवंशनाथं कारुण्यरूपं करुणाकरंतं श्रीरामचंद्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरं आरुह्य कविताशाखां वंदे वाल्मीकिकोकिलं आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् आपदाम् अपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवबीजानां आर्जनं सुखसंपदां तर्जनं यमदूतानां राम रामेति गर्जनं भर्जनं भवबीजानां आर्जनं सुखसंपदां तर्जनं यमदूतानां राम रामेति गर्जनं रामो राजमणिः सदा विजयते रामं रमेशं भजे रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्तिपरायणं परतरं रामस्य दासोऽस्म्यहं रामान्नास्तिपरायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तकुलः सदा भवतु मे भो राम मामुद्धरा रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरा रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमू रामाय तस्मै नमः रामान्नास्तिपरायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धर भो राम मामुद्धर श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वराणने श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं रामनाम वराणने कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते हरिः ओम् श्रीरामचन्द्रपरब्रह्मणे नमः श्रीरामरक्षास्तोत्रं सम्पूर्णम्।
बलं विष्णोः प्रवर्धतां बलं विष्णोः प्रवर्धतां बलं विष्णोः प्रवर्धतां।